वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ नत्वा अद्यतन वर्गस्य प्रारम्भं कुर्मः। आदौ कालिदासस्य उक्तिः भिन्नरुचिर्हि लोकः। बहुविधजनाः सन्ति लोके, सर्वेषाम् अभिरुचिः एकत्र एव अस्ति इति न, बहुषु विषयेषु अभिरुचिः भवति। नाट्यविषये एकस्य अभिरुचिः भवति, संगीतविषये भवति, पठनविषये भवति, पठने अपि गणितविषये एकस्य अभिरुचिः भवति, एकस्य भाषाविषये भवति। एवं विभिन्न विषयाः भवन्ति, जनाः अपि विभिन्नाः सन्ति। अतः लोके विद्यमानानां जनानाम् अभिरुचिः समानरूपेण न भवति, भिन्नरूपेण भवति। वयं सर्वे संस्कृतभारत्याः कार्यकर्तारः वयं वाक्यमिदम् अवगच्छामः। कदाचित् अस्मान् उद्दिश्य कालिदासः उक्तवान् स्यात्। कारणं यदा संस्कृतवर्गं चालयामः, शिबिरं चालयामः, शिबिरे विभिन्नाः विषयाः भवन्ति, बिन्दवः बहवः भवन्ति। यदा शिबिरस्य आरम्भं कुर्मः, गीतेन आरम्भं कुर्मः। शिबिरं ये आगच्छन्ति, आगन्तॄणां मध्ये केचन गीतप्रियाः भवन्ति, अतः गीतेन आकृष्टाः भवन्ति। गीतं गातुं पठितुं ज्ञातुं शिबिरम् आगच्छन्ति। कथाप्रियाः भवन्ति, कथां श्रोतुम् आगच्छन्ति जनाः। हास्यगणिकां ज्ञातुम् इच्छन्ति, तदर्थम् आगच्छन्ति। एवं विभिन्न विषयाः भवन्ति शिबिरे। अतः सर्वत्र वयं प्राधान्यं दद्मः। गीते भवति, कथाकथने भवति, वाक्यरचना सन्दर्भे भवति, एवं सर्वत्र वयं कुर्मः। तदा एकैकस्य जनस्यापि अभिरुचिः भवति, गीतस्य, कथाकथने, वाक्यरचनायाम्, एवं भिन्नभिन्न स्थाने भवन्ति, अभिरुचिः भवत्येव। अतः सर्वे आकृष्टाः भवन्ति। तदर्थमेव शिबिरस्य स्वरूपं पश्यन्तु, सर्वं मिश्रणं भवति। सम्भाषणप्रदर्शनं भवति, बन्धुवाचकशब्दाः भवन्ति, वेशभूषणादि विषयेषु वाक्यानि भवन्ति, विभिन्नवस्तूनि वयं प्रदर्शयामः। एतत् सर्वम् आकर्षणकरं भवति। तदर्थमेव शिबिरचालने सर्वं मिश्रितम् अस्ति। वयं सर्वत्र प्राधान्यं दत्वा शिबिरं चालयामः। तदा ये अस्माकं शिबिरं प्रति आगच्छन्ति सर्वे आकृष्टाः भवन्ति। एवं वयं संस्कृतकार्यं सर्वं मिश्रणं कृत्वा कुर्मः। गीतं, कथा, सम्भाषणम्, एवं भिन्नभिन्नम्। अनन्तरं यदा संस्कृतसप्ताह आचरणं कुर्मः, तत्र मिश्रणकार्यक्रमः, भाषणकार्यक्रमः भवति, नाटकं भवति, सर्वं मिश्रणं भवति। तदा सर्वेषामपि
संतृप्तिः भवति। तद्वारा संस्कृतं पठितुं बहवः जनाः आगच्छेयुः। तदर्थं प्रयत्नं कुर्मः। अद्यतन वर्गः अलङ्कारविषये वयं पश्यामः। गतवर्गे कथं कालिदासः संप्रदायविषये काव्येषु स्वश्लोकेषु प्रतिपादनं कृतवान्, कथं वर्णितवान् इति दृष्टवन्तः। तस्य अनुवर्तनरूपेण अद्यापि पश्यामः। सन्दर्भः समानः एव। नाम गतवर्गे दृष्टवन्तः पार्वत्याः विवाहसन्दर्भः, विवाहदिनं। विवाहदिने सा मङ्गलस्नानं समाप्य दुकूलवस्त्रं धरति। अद्यापि अन्यमेकं श्लोकं पश्यामः। क्षीरोदवेळेव सफेन पुञ्जा पर्याप्तचन्द्रेव शरत्रियामा नवं नवक्षोमनिवासिनी सा भूयो बभौ दर्पणमादधाना। अस्मिन् श्लोके कालिदासः पार्वत्याः सौन्दर्यं इतोपि अधिकं जातम् इति वर्णयति। सौन्दर्यवर्धनस्य कारणं किम् इति उक्त्वा कीदृशं सौन्दर्यम् इति वक्तुम् उदाहरणं ददाति। प्रकृतिप्रियः कालिदासः, अतः प्रकृतिं प्रदर्श्य सः पार्वत्याः सौन्दर्यं कथम् इति वर्णयति। क्षीरोदवेला इव, क्षीरोदवेला इव सफेन पुञ्जा पर्याप्तचन्द्रा इव शरत्रियामा नवं नवक्षौम निवासिनी सा भूयः बभौ दर्पणम् आदधाना। अत्र पार्वती देवी मंगलस्नानानन्तरं श्वेतदुकूलवस्त्रं धृतवती। अनन्तरं सा दर्पणं हस्ते धरति। एतदेव वर्णनविषयः। अलङ्काररीत्या वदामः उपमेयम् इति वदामः। मङ्गलस्नानं समाप्य नूतनं वस्त्रं, दुकूलवस्त्रं धरति। अनन्तरं हस्ते दर्पणं धरति, गृह्णाति। एतं दृश्यं यदा पश्यामः पूर्वतन अपेक्षया इदानीं पार्वत्याः सौन्दर्यं वर्धते, वर्धमानम् अस्ति। किन्तु सौन्दर्यं वर्धते इति वदामः, किन्तु सः साक्षात् सौन्दर्यं वर्धते इति न उक्तवान्। किन्तु उदाहरणं प्रदर्श्य तद्वारा रसिकैः यातव्यम्, रसिकान् सूचयति। कथम् आसीत् सा, इदानीं प्रकृतिं प्रदर्शयति। क्षीरोदवेलेव, क्षीरोदवेला इव। क्षीरोदं नाम
क्षीरसागरम् क्षीरसागरस्य वेला नाम तीरम् इत्यर्थः समुद्रतीरः क्षीरसागरस्य तीरं क्षीरसागर तीरम् इव क्षीरोदवेला इव कथमस्ति वेला तत्र विशेषणम् एकं योजितवान् अस्ति सफेनपुञ्जा शिबिरेषु वयं वदामः फेनकम् इति वदामः स्नानफेनकम् वस्त्रफेनकम् इति वदामः किमर्थं तस्य नाम फेनकम् इति फेनः तमिळ् भाषायां नोरै इति वदामः फोम् इति वदामः आङ्ग्लभाषायां तत् ददाति यदा फेनकस्य उपयोगं करोति ततः किम् आगच्छति फेनम् आगच्छति स्नानफेनकं वा भवतु वस्त्रफेनकं वा भवतु ततः फेनः आगच्छति अतः फेनकम् इति अत्र समुद्रे तरङ्गाणां चलनं यदा भवति बहु वेगेन चलति तदा फेनानाम् उद्भवः भवति उत्पत्तिः भवति तरङ्गाणां स्पर्शनं कुत्र भवति तीरे भवति अतः फेनराशिः पुञ्जं पुञ्जः नाम राशिः समूहः इत्यर्थः फेनपुञ्जा फेनराशिः तत्र वेला मध्ये भवति तीरे भवति आवृता भवति वेला अथवा आवृतं भवति तीरम् सफेनपुञ्जा क्षीरोदवेला इव यथा फेन समूहेन युक्ता समुद्रवेला क्षीरसमुद्रवेला अस्ति तथा पार्वती अस्ति सा नाम अत्र पार्वती सा कथमस्ति तस्याः पार्वत्याः विषये एकविशेषणं योजयति नवक्षौम निवासिनी नव नूतन क्षौम निवासिनी दुकूल वस्त्रधारिणी नूतन दुकूल वस्त्रधारिणी अस्ति वस्त्रस्य दुकूल वस्त्रस्य वर्णः श्वेतः अस्ति अतः नूतन श्वेत दुकूल वस्त्रधारिणी अस्ति यथा वेला क्षीरोद वेला फेनपुञ्जा अस्ति तथा अतः श्वेतत्वं स्थानद्वयेपि अस्ति पार्वत्याः विषये तस्याः वस्त्रं दुकूलवस्त्रं श्वेतयुक्तमस्ति तत्र समुद्रतीरं क्षीरोदवेला श्वेतयुक्ता तत्र किं कारणं तत्र फेनः अस्ति इति कारणेन अतः वस्त्रविषये उक्तवान् अतः यथा वयं समुद्रं पश्यामः फेनयुक्त वेलां पश्यामः समुद्रतीरं पश्यामः तस्य सौन्दर्यं कीदृशं भवति सौन्दर्यं दृष्ट्वा अस्माकम् आनन्दः भवति किल एवमेव पार्वती देव्याः सौन्दर्यम् अस्ति एकम् द्वितीयः विषयः अस्ति हस्ते सा दर्पणं धरति दर्पणः मंगलवस्तु अस्ति
सामान्यं यदा पूजा दिनेषु विशेष दिनेषु बालिकानां ज्येष्ठानां यदा पूजनं कुर्मः नमस्कारादिकं कुर्मः तत्र कुङ्कुमं हरिद्राकु चूर्णं ताम्बूलं वलयः अथवा कङ्कणानि अनन्तरं दर्पणम् अपि योजयित्वा वयं दद्मः। गृहेषु एकः सम्प्रदायः अस्ति। कारणं किं? दर्पणः मङ्गलवस्तु अस्ति। अतः विवाहः मङ्गलकर उत्सवः अस्ति। अतः तस्मिन् सन्दर्भे पार्वती देव्याः हस्ते दर्पणः अस्ति। एकः सम्प्रदायः। विवाहदिने हस्ते दर्पणस्य ग्रहणम् इति। दर्पणम् आदधाना सा कथमस्ति? पूर्वं नवक्षौम निवासिनी सा सफेन पुंजा क्षीरोदवेला इव इति उक्तवान्। इदानीं नवं दर्पणम् आदधाना, नूतनं दर्पणम् हस्ते स्वीकरोति, तदा सा कथमस्ति? अत्यन्त प्रकाशयुक्ता अस्ति। कथमिव इति उदाहरणं ददाति। पर्याप्तचन्द्रेव शरत्रियामा। शरत्रियामा शरत्काल रात्रि वेला, रात्रि समयः, विशिष्य शरद ऋतु अस्ति। शरद ऋतौ रात्रिकाले मेघाः आवृताः न भवन्ति, अत्यंत शुभ्रं भवति। अतः तत्र प्रकाशः अधिकः भवति। तस्मिन् ऋतौ शरत्काले पर्याप्तचन्द्रा, पूर्णचन्द्रा, पर्याप्तचन्द्रा नाम पूर्णचन्द्रा। पूर्णचन्द्रः यदा भवति आकाशे शरत्काले कथं भवति तस्य सौन्दर्यं? प्रकृतेः सौन्दर्यं कीदृशं भवति? तादृशं सौन्दर्यम् आसीत् पार्वत्याः। तत्र आकाशे नक्षत्राणि भवन्ति, अनन्तरं पूर्णचन्द्रः। अत्र भिन्न भिन्न मालाः सन्ति, अलङ्कार वस्तूनि सन्ति, तेन सह वस्तूनि सन्ति, तैः सह हस्ते किमस्ति? दर्पणः अस्ति। अतः दर्पणः तस्य स्वरूपं कथमस्ति? चक्ररूपेण अस्ति, चन्द्रवत् अस्ति। अतः कालिदासः आकाशे शरत्काले आकाशे पूर्णचन्द्रं यदा पश्यामः तथा तस्याः सौन्दर्यं, चन्द्रस्य सौन्दर्यं कथा अस्ति, कथमस्ति तथा पार्वत्याः सौन्दर्यम् अस्ति इति वर्णयति। अतः पार्वती स्वभावेन सुंदरी एव। सौन्दर्यस्य वर्धनं जातं केन कारणेन? नूतन वस्त्रं धृतवती, हस्ते दर्पणं गृहीतवती। एतत् द्वयेन तस्याः सौन्दर्यम् इतोपि वर्धितं। भूयो बभौ, भूयः नाम इतोपि अधिकं, बभौ चकास, शोभते सा, सा शोभते, शोभते नाम तस्याः शोभायाः वर्धनं जातम् इत्यर्थः। कथमिव? उदाहरणं ददाति वस्त्रदृष्ट्या। उदाहरणं ददाति क्षीरोदवेला। कथमस्ति? तत्र
उपमान सहितं वदा विशेषण सहितं वदामः सफेन पुञ्जा क्षीरोदवेला इव फेन राशि सहिता क्षीरसागर वेला यथा अस्ति तथा अनन्तरं दर्पणं गृह्णाति सा तया दृष्ट्या तस्याः वर्णनं कथं करोति कथम् उपमानं ददाति पर्याप्तचन्द्रेव शरत्रियामा शरत्कालरात्रौ यथा आकाशे पूर्णचन्द्रः भवति तथा तादृशसौन्दर्ययुक्ता अस्ति पार्वती इति अतः अंशद्वयं मनसि निधाय सः उपमानं दत्तवान् अस्ति एकं पार्वती क्षीरोदवेला इव अस्ति तत्र पार्वती इदानीं नव क्षौम निवासिनी अस्ति नव क्षौम निवासिनी पार्वती सफेन पुंजा क्षीरोद वेला इव अस्ति वस्त्रदृष्ट्या अनन्तरं दर्पणं हरति धरति तया दृष्ट्या नवं दर्पणम् आदधाना पार्वती कथमिव अस्ति शरत्रियामा पर्याप्तचन्द्रा इव अस्ति अतः वस्त्रदृष्ट्या क्षीरोदवेला अनन्तरं दर्पणदृष्ट्या पूर्णचन्द्रा इति उक्तवान् अस्ति कालिदासः इव इति अस्ति अतः उपमावाचकम् अस्त्येव सौन्दर्यस्य वर्धनं जातम् इति पूर्णचन्द्रस्य सौन्दर्यम् अस्त्येव आकर्षणम् अस्त्येव किन्तु यदा वर्षाकाले चन्द्रस्य शोभां द्रष्टुं न शक्नुमः कारणं मेघैः कृष्णवर्णमेघैः आवृतः भवति चन्द्रः किन्तु शरत्काले श्वेतवर्णमेघाः एव भवन्ति तेन कारणेन पूर्णतया पूर्णचन्द्रस्य शोभां ज्ञातुं शक्नुमः द्रष्टुं शक्नुमः सौन्दर्यं ज्ञातुं शक्नुमः एवं पार्वती देव्याः मुखशोभा सौन्दर्यं वर्धमानम् अस्ति स्वभावेन सुन्दरं मुखमेव किन्तु अस्मिन् सन्दर्भे दर्पणसहिता अस्ति सा नूतनवस्त्रधारिणी अस्ति सा तस्याः शोभा वर्धमाना इति उक्तवान् इदानीम् अग्रिमम् एकं श्लोकं पश्यामः तत्र यदा विवाहार्थं जनाः आगच्छन्ति वधूपक्षतः जनाः भवन्ति वरपक्षतः जनाः भवन्ति जनसम्मर्दः तत्र भवति इदानीं कालिदासः वधूपक्षतः बन्धुजनाः मित्राणि सर्वे मित्रजनाः आगच्छन्ति एकत्र तिष्ठन्ति वरपक्षतः वरस्य बन्धुजनाः मित्रगणाः तिष्ठन्ति यदा विवाहमण्डपस्य द्वारम् उद्घाटितं भवति तदा सर्वे प्रविशन्ति तदा मौनेन प्रविशन्ति वा तत्र शब्दः भवति तदपि शोभायात्रारूपेण आगच्छन्ति मङ्गलवाद्यं भवति
अनन्तरं वाहनम् आगच्छति चेत् वाहनेन यदा आगच्छन्ति वाहनस्य शब्दः भवति। अनन्तरं जयघोषं कुर्वन्ति। अनन्तरं सन्तोष उत्सवः अस्ति, विवाहः, तेन कारणेन सन्तोषेण गीतं गीत्वा आगच्छन्ति। एवं शब्दघोषः तत्र भवति, उद्घोषः भवति। उद्घोषसहितं यदा वरपक्षजनाः वधुपक्षजनाः मिलित्वा प्रविशन्ति, तथा अत्र पार्वती अनन्तरं शिवः द्वयोः बन्धुजनाः यदा भवनस्य नगरस्य प्रवेशं कुर्वन्ति, तदा महान् सम्मर्दः अस्ति, उद्घोषः अस्ति इति वर्णयति कालिदासः। श्लोकं पश्यामः। वर्गावुभौ देवमहीधराणाम् द्वारे पुरस्योद्घटितापिधाने समीयतुर्दूरविसर्पि घोषौ भिन्नैकसेतु पयसामिवोघौ। वर्गौ उभौ देव महीधराणां द्वारे पुरस्य उद्घटित अभिधाने समीयतुः दूरविसर्पि घोषौ भिन्नैकसेतु पयसा इव ओघौ। इदानीं वर्गौ उभौ वर्गौ पक्षद्वयमस्ति, वधूपक्षः वरपक्षः। अतः वर्गौ गणौ, उभौ गणौ देव महीधराणां गणौ। देवगणः अनन्तरं महीधरगणः। महीधरः नाम पर्वतः इत्यर्थः। अतः शिवस्य सम्बन्धिनः जनाः देवगणाः आगच्छन्ति, भूतगणाः आगच्छन्ति, सर्वे देवलोकात् आगच्छन्ति। अनन्तरम् अत्र हिमवतः बन्धुजनाः आगच्छन्ति। अतः देवमहीधराणाम् उभौ वर्गौ। ते मौनेन आगच्छन्ति वा? न, कोलाहलं कृत्वा आगच्छन्ति, मङ्गलवाद्यसहितम् आगच्छन्ति, वाहनेन आगच्छन्ति। अतः शब्दः सर्वत्र प्रसारितः अस्ति। दूरविसर्पि घोषौ, घोषः नादः शब्दः सर्वत्र प्रसारितः अस्ति। बहु दूरतः यदा ते आगच्छति बहु दूरात् एव शब्दः ज्ञायते एव। इतः यदा शब्दं कुर्वन्ति बहु दूरपर्यन्तं शब्दः गच्छति, प्रसारितः। अतः दूरविसर्पि घोषौ उभौ वर्गौ। अतः मङ्गलवाद्यसहितं, मङ्गलशब्दसहितं, मङ्गलगीतसहितं हिमवतः बन्धुजनाः, शिवस्य बन्धुजनाः सर्वे आगच्छन्ति। कुत्र आगच्छन्ति? नगरम् आगच्छन्ति, पुरस्य द्वारे। इदानीं हिमवतः पुरं नगरम् आगच्छन्ति, तस्य द्वारप्रवेशस्थानं यदा आगच्छन्ति, द्वारस्य यदा उद्घाटनं भवति तदा तेषां प्रवेशः भवति। एकत्र देवगणाः,
एकत्र पर्वतगणाः तेषां बन्धुजनाः मिलित्वा प्रविशन्ति तदा किं भवति सम्मर्दः भवति एकैकस्य शरीरस्य घट्टनं भवति अहं प्रथमं गच्छामि इति अहमहमिकया सन्तोषेण ते प्रविशन्ति तेन कारणेन शरीर स्पर्शनं भवति वाद्यघोषः भवति मङ्गलवाद्यं भवति अनन्तरं मङ्गलशब्दः गीतं सर्वम् आगच्छति वयं गच्छामः इति आनन्देन सम्भाषणं कृत्वा यदा प्रविशन्ति तत्र स्थानं तु लघु भवति अतः तत्र यदा प्रविशन्ति सशब्दं ते गच्छन्ति अनन्तरं घट्टनं कृत्वा गच्छन्ति स्पर्शनं शरीरस्पर्शनं कृत्वा ते अन्तः गच्छन्ति नाम सम्मर्दः अस्ति तत्र इति तदेव तात्पर्यम् इदानीम् एतं दृश्यं वर्णयितुं कालिदासः एकम् अन्यं दृश्यं प्रदर्शयति इदानीं वयं जानीमः मेठूर् इति एकं स्थानमस्ति तत्र वर्षाकाले यदा जलम् आगच्छति वृष्टिः भवति अधिकजलम् आगच्छति तदा एकत्र वयं स्थापयामः तत्र एकः सेतुः अस्ति डैम् इति वदामः तत् भवति यदा आवश्यकता अस्ति कृषिनिमित्तम् आवश्यकम् अस्ति तदा किं कुर्वन्ति तस्य कवाटस्य उद्घाटनं कुर्वन्ति तदा जलप्रवाहः भवति यदा शटर इति वदन्ति किल तस्य कवाटः सेतुमध्ये जलम् एकपार्श्वे अस्ति किन्तु तत्र भित्तिः अस्ति भित्तौ एकः कवाटः अस्ति कवाटस्य एकस्य कवाटस्य यदा किञ्चित् मात्रेण उद्घाटनं करोति तदा बहु वेगेन दक्षिणतः पार्श्वतः अपि जलम् आगच्छति बहु वेगेन प्रवहति तदा सशब्दं प्रवहति तदेव उदाहरणरूपेण दत्तवान् अस्ति मेटूर् डैम् इति न उक्तवान् सामान्य सेतु इति उक्तवान् अस्ति भिन्नैकसेतु पयसाम् ओघौ इव ओघौ ओघः नाम प्रवाहः जलप्रवाहः कुतः आगच्छति पयसाम् ओघौ जलस्य प्रवाहः पूर्वं जलं स्थगितमस्ति इदानीं तत्र उद्घाटितमस्ति रन्ध्रम् अस्ति भग्नम् इति भिन्नं नाम अत्र पूर्वं पिहितमस्ति इदानीं तत् उद्घाटितमस्ति इति चिन्तयतु भिन्नैकसेतु सेतु मध्ये जलं तिष्ठति किन्तु यदा द्वारस्य उद्घाटनं करोति कवाटस्य उद्घाटनं करोति तदा स्थानद्वयतः बहु वेगेन जलस्य प्रवाहः भवति जलप्रवाहः यदा भवति तदा शब्दः अपि आगच्छति शब्दसहितं तत्र जलप्रवाहः भवति तथा आसीत् देवगणानां पर्वतगणानां प्रवेशसन्दर्भे इति वर्णितवान् अस्ति कालिदासः वर्गौ उभौ देव महीधराणां वर्गौ उभौ कीदृशौ उद्घटित
अभिधाने यदा द्वारस्य उद्घाटनम् अभवत् तदा दूरविसर्पिघोषौ इति वर्गौ उभौ अस्ति किल तस्य विशेषणम्। देवमहीधराणां वर्गौ उभौ वर्गौ कीदृशौ दूरविसर्पिघोषौ सशब्दं दूरात् अतः शब्दः बहु दूरं प्रसारितः भवति। एवं उच्चैः घोषणं कृत्वा प्रविशन्ति। यदा नगरस्य द्वारम् उद्घाटितं भवति तदा इति। कथमिव भिन्नैकसेतु पयसाम् ओघौ इव। सेतुः अस्ति, तत्र जलं तिष्ठति, स्थगितमस्ति। यदा तत्र एकस्मिन् स्थाने तस्य उद्घाटनं करोति, कवाटस्य उद्घाटनं करोति, तदा जलस्य प्रवाहः भवति। जलप्रवाहौ इव। ओघः नाम प्रवाहः। पयसाम् ओघौ जलप्रवाहौ इव। भिन्नैकसेतु पयसाम् इव ओघौ, पयसाम् इव ओघौ इति वर्णनं कृतवान् अस्ति। अत्र उभौ वर्गौ सघोषौ द्वारे यदा द्वारम् उद्घाटितमस्ति तदा प्रविशन्ति। कथमिव सेतोः कवाटस्य प्रवेशः, कवाटस्य उद्घाटनं यदा भवति, जलप्रवाहस्य प्रवेशः यथा भवति तथा इति वर्णितवान् अस्ति। अतः सम्मर्दविषये सामान्यतया वयं विवाहमण्डपेषु अथवा उत्साहदिनेषु देवालयेषु एतादृशं दृश्यं वयं पश्यामः एव। अत्र विवाहसन्दर्भे कथम् आसीत् जनानां गमनागमनम् इति सुन्दरतया कालिदासः वर्णितवान् अस्ति। तादृशं वर्णनं पौनःपुन्येन पठित्वा आस्वादनं कुर्मः। अग्रिमवर्गे अन्यं विषयं वयं स्वीकुर्मः। धन्यवादः। वदतु संस्कृतं, जयतु भारतं। नमस्कारः।